श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। अच्छा लक्षणया कर्तुः उक्तत्वात् सामानाधिकरण्यं तदेव किल। पिङ्गाक्ष्यादि यौगिकानामपि द्रव्यवाचित्व अनापत्तेः। एवं वैश्वदेवी इत्यादि दर्शितानामपि अनेकमन्यपदार्थे हास्यदेवता इत्यनुशासनेन पिङ्गे अक्षिणी यस्याः विश्वे देवाः देवताः अस्याः इति विग्रहदर्शनात् प्रधानषष्ट्यर्थे एव अनुशासनलाभात्। तथा च ऋणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इति वाक्ये द्रव्य अनुक्तेः आरुण्यस्य स्ववाक्योपात्तद्रव्ये एव अन्वयप्रतिपादक अरुणाधिकरण उच्छेदापत्तिः। द्रव्यवाचकत्व साधकमूलयुक्तेः सामानाधिकरण्यस्य उक्तरीत्या उपपत्तेः इति प्रपञ्चितं विस्तरेण बृहद्वैयाकरणभूषणे। लक्षणया कर्तुः उक्तत्वात् सामानाधिकरण्यं च न। कुत्र तत्र नास्ति। पूर्वं किमुक्तं पचति देवदत्तः इत्यत्र अभेदान् वेदः तद् कर्तुः वाच्यत्वम् आवश्यकं न च अभेदबोधे समानविभक्तिकत्वं नियामकत्वम् इति उक्तं किल। यत्र अभेदबोधः इष्टः तत्र उभयोः समानविभक्तिकत्वं स्यात्। वृक्षनिम्बयोः अभेदबोधः इष्टः, वृक्षनिम्बयोः अभेदबोधः इष्टः। यः वृक्षः सः निम्बः, यः निम्बः सः वृक्षः इत्येवं निम्ब अभिन्नः वृक्षः अथवा वृक्षाभिन्नः निम्बः इति अभेदबोधः इष्टः। तत्र उभयोः समानविभक्तिकत्वे सत्येव तादृशबोधः सम्भवति। निम्बः वृक्षः इत्येवम्। अतः किमुक्तं पचति देवदत्तः इत्यत्र इदमेव प्रारम्भः अयमेव। ती प्रत्ययार्थस्य कर्तुः सामान्यरूपस्य देवदत्तपदार्थस्य देवदत्तप्रातिपदिकार्थस्य च अभेदबोधः भवति इत्युक्ते तदानीं प्रश्नः कृतः न च समानविभक्तिकत्वे सत्येव अभेदबोधः देवदत्तः इति प्रथमाविभक्तिकत्वं विद्यते। ती पचति इत्यत्र तावत् प्रथमाविभक्तिकत्वं पचति इति पदस्य नास्ति। अतः तदर्थस्य ती आख्यातार्थस्य कर्तुः तत्र अभेदबोधः न भवति इति एवम् आक्षेपः कृतः। तदानीम् उक्तम् अभेदबोधे समानविभक्तिकत्वं नियामकत्वम् इति अयं नियमः त्वया यः स्वीकृतः सः असाधुः। किं कारणं? सोमेन यजेत स्तोकं पचति राजपुरुषः इत्यादौ समानविभक्तिकत्वं नास्ति, परन्तु अभेदबोधः तत्र सर्वत्र तवापि इष्टः ममापि इष्टः। एवञ्च यत्र यत्र अभेदबोधः तत्र तत्र समानविभक्तिकत्वम् इति अयं नियमः न कार्यः इति उक्तम्। तदनन्तरं लक्षणया कर्तुः उक्तत्वात् सामानाधिकरण्यम् इति सः वदति। लक्षणया कर्तुः उक्तत्वात् इत्युक्ते तस्य एवम् आग्रहः विद्यते आख्यातस्य वाच्यार्थः कर्ता न, तत्रैव तस्य आग्रहः विद्यते। एवं च पचति इत्यत्र कर्तुः प्राप्तिः कर्तुः बोधः कथं भवति इत्युक्ते लक्षणया भवति। एवं च लक्षणाव्यापारेण पचति इत्युक्ते कर्तृरूपस्य अर्थस्य अभिधया बोधकः यः कोऽपि शब्दः तत्र नास्ति। गङ्गायां घोषः इत्यत्र स्थिररूपस्य अर्थस्य प्रतीतिः भवति, परन्तु स्थिररूपस्य अर्थस्य बोधकं पदं किमपि तत्र विद्यते वा, अभिधायकं पदं विद्यते वा, नास्ति। तथापि बोधः भवति। तद्वत् पचति इत्यत्र कर्तृबोधः कथं भवति? लक्षणया भवति। लक्षणया प्राप्तस्य कर्तुः प्रथमान्तपदेन सह समानाधिकरण्यम् अस्माभिः अन्कित्। एवञ्च अन्यं पन्थानं सः आश्रयति। इतः पूर्वं समानविभक्तिकत्वम् इति एवं रीत्या उक्तं, समानविभक्तिकत्वं नास्ति, अतः आख्यातस्य कर्ता एव अर्थः इति वैयाकरणः अवदत्। सः अन्यथा वदति न न,
लक्षणया सह प्राप्तः कः कर्ता लक्षणाप्राप्तकर्ता सः प्रथमान्तपदार्थस्य सामानाधिकरणं सम्भवति इति सः इदानीं स्वस्य वादं पुरतः निक्षिप्तवान् लक्षणया कर्तुः उक्तत्वात् सामानाधिकरण्यम् न च एवं न वक्तव्यं किं कारणं पिङ्गाक्ष्यादि यौगिकानामपि द्रव्यवाचित्व अनापत्तेः तर्हि पिङ्गा अरुणया पिङ्गाक्ष्या एकहायन्या इति किञ्चित् वाक्यं विद्यते तत्र पिङ्गाक्षी इति तत् पदं कथं विद्यते यौगिकं विद्यते तादृशपदानामपि तादृशपदानां द्रव्यवाचित्वम् वाचित्वम् इत्युक्ते शक्तिः विद्यते इति अङ्गीकर्तव्यं புரியுதா வாச்சித்வம்னா அந்த சப்தத்துக்கே சக்தி இருக்குன்னு அங்கீகாரம் பண்ணணும் लक्षणया पचति इत्यत्र कर्तुः प्राप्तिः लक्षणया भवति इत्युक्ते पिङ्गाक्षी इत्यादि शब्देभ्यः अपि द्रव्यस्य बोधः कथं भवेत् लक्षणया एव भवेत् अभिधया न भवेत् पिङ्गाक्ष्यादि यौगिकानाम् अपि द्रव्यवाचित्व अनापत्तेः कथमिति तदनन्तरं वदति सः एवं वैश्वदेवी इत्यादि तर्जितानामपि वैश्वदेवी इत्यादि तर्जितानामपि वाच्यः अर्थः द्रव्यरूपः न स्यात् अनेकमन्यपदार्थे सास्य देवता इत्यनुशासनेन पिङ्गाक्षी इत्यत्र कथम् अनेकम् अन्यपदार्थे पिङ्गे अक्षिणी यस्याः सा पिङ्गाक्षी वर्तिपदार्थः अन्यपदार्थः यानि पदानि वर्तन्ते तानि वर्तिपदानि इति उच्यन्ते समासे यानि पदानि श्रूयन्ते यानि पदानि श्रवणविषयी भवन्ति तानि पदानि वर्तिपदानि इत्युच्यन्ते तेषां पदानां ये अर्थाः ते वर्तिपदार्थाः श्रूयमाणानां पदानाम् अपेक्षया अर्थात यत् पदं न श्रूयते तत् भिन्नपदार्थम् अन्यपदं तत् अन्यपदम् इति उच्यते இது வா டெக்னிக்கல் இதெல்லாம் ஞாபகம் வச்சுருந்தா மேலே கொஞ்சம் புரியுமா உங்களுக்கு தெரியுமா அதெல்லாம் தெரியும்னா மேலே போயிடுறேன் பிரதி பதார்த்தம் அந்நிய பதார்த்தம்லாம் தெரிஞ்சிருக்கலாம் இல்லையா தெரியாதா சின்ன சின்ன விஷயம்தான் அது தெரியலன்னா மேலே வரக்கூடாது अन्यपदम् इत्युक्ते यत् पदम् अत्र नास्ति समासे नास्ति अथवा प्रयोगे नास्ति तत् पदम् अन्यपदम् इति उच्यते अन्यपदस्य अर्थः अन्यपदार्थः पीताम्बरः इत्युक्ते तत्र श्रोत्रविषयतया यत् पदं विद्यते इति यदि विचिन्तयामः तदानीं पीतपदम् अम्बरपदं च श्रुतिगोचरं भवति पीतपदस्य पीतत्वम् अर्थः अम्बरपदस्य अम्बरत्वम् अर्थः तर्हि विष्णुरूपस्य अर्थस्य प्रतीतिः भवति अस्माकं पीताम्बरः आगच्छति इत्युक्ते विष्णुः आगच्छति परन्तु विष्णुवाचकं पदं तत्र विद्यते वा तर्हि विष्णुरूपः अर्थः अन्यपदार्थः विष्णुः इति पदम् अन्यत् पदं पीतम् अम्बरम् अथवा पीता अम्बर इत्येतद् उभयमपि वर्तिपदम् इति उच्यते पीतत्वम् अम्बरत्वम् इत्येतत् सर्वं वर्तिपदार्थौ इत्युच्यते ज्ञायते वा ज्ञायते तर्हि अन्यपदार्थम् अन्यत् यत् अन्यत् पदं तस्य पदस्य यः अर्थः तस्मिन् अर्थे अर्थात् तत् अर्थं बोधयितुं तत् अर्थं न तु लक्षणया अपि तु अभिधया लक्षणाலாம் இல்லை अन्यपदத்தினுடைய அர்த்தத்தை சொல்றதுக்கு இவருக்கு ஃபுல் ரைட்ஸ் அப்படியே வச்சுக்கோ सः न आगच्छति अतः तस्मै यत् देयं तत्सर्वं मह्यं देहि इति कश्चन पृच्छति भोजनार्थं शिवगुहः नागच्छति सः होटलं प्रति गच्छति अतः तस्मै यत् भोजनं विद्यते तत् मह्यं दीयताम् इति अयं पृच्छति अयं कश्चन प्रकारः अन्यः प्रकारः शिवगुहः तस्मै यत् देयं तत् मया एव प्राप्तव्यम् इति सः लिखित्वा मम सकाशे किम् उच्यते तस्य पवर ऑफ अटॉर्नी इति उच्यते तत् दत्तवान् इति यदि वयं
प्रदर्शयामः तर्हि सा कथा अन्या विद्यते। तत्र अन्यपदार्थं वर्ति पदानि लक्षणया बोधयन्ति इत्युक्ते सा कथा अन्या। अभिधया इत्युक्ते अस्यैव स्वतः शक्तिः विद्यते। यद्यपि इदानीं पीतशब्दः एव श्रूयते, अम्बरशब्दः एव श्रूयते, तथापि अनयोः उभयोः विष्णुरूपस्य पदार्थस्य बोधने शक्तिः विद्यते। तत्र किं प्रमाणम्? अनेकम् अन्यपदार्थे वाच्ये अनेकं पदं समस्यते इति विद्यते। तदनन्तरं सास्य देवता इति अत्र पश्य, सा अस्य देवता वैश्वदेवी इति विद्यते। विश्वे देवा, तत्र वैश्वदेवी इत्यत्र कथं विग्रहः, कथं विवरणम् इत्युक्ते, विश्वे निद्रा, किमर्थम् एतादृशी निद्रा आयाति तव? उत्तिष्ठ, आरम्भप्रभृति सः निद्राति। यदा मया श्लोकः आरब्धः ततः अहं पश्यामि सः निद्राति। एवमेव किं शरीरकम्पः भवति तस्य। विश्वे देवाः देवताः अस्य इति किं निर्दिश्यते इत्युक्ते सूक्तं निर्दिश्यते अथवा हविः निर्दिश्यते। अस्य इति किं ग्राह्यं? सूक्तम् अथवा हविः। अस्य हविषः देवताः के इति प्रश्ने विश्वे देवाः। अस्य सूक्तस्य देवताः के इति प्रश्ने विश्वे देवाः। विश्वे देवाः देवताः अस्य। इदं तावत् वाक्यं विवृतं कथं विद्यते? तत्र विवरणवाक्यं विद्यते। इदानीं पश्य, विश्वे देवाः इति पदं कमर्थं बोधयति इत्युक्ते विश्वे देव नामकान् कांश्चित् बोधयति तत् पदम्। देवताः इति पदं तावत् येषु देवतात्वं विद्यते, येषु यदि देवतात्वं त्वयि स्यात् तर्हि त्वां बोधयेत् तत्पदम्। विश्वे देवाः एव देवताः इति न, अग्निः अपि कुत्रचित् देवता स्यात्, पितरः अपि कुत्रचित् देवताः स्युः। एवञ्च देवतात्वं यत्र यत्र विद्यते तत् सर्वमपि बोधयति देवतापदम्। अस्य इति पदं तावत् सूक्तं बोधयति अथवा हविः बोधयति। इदानीं तावत् सर्वमपि पदं विद्यते, विश्वे देवाः देवताः अस्य इति। परन्तु अस्मिन् अर्थे प्रत्ययः विधीयते आचार्येण सास्य देवता इति सूत्रेण। सा इति देवता विशेषः उच्यते। प्रकृते देवता विशेषः कः? विश्वदेवाः। अस्य इति कः उच्यते? सूक्तम् अथवा हविः। देवता, तत्र विश्वे देवानां हविषः च मध्ये कः सम्बन्धः इत्युक्ते एतेषां देवता एतन्निरूपितदेवतात्वं तत्र विद्यते। कुत्र विद्यते? विश्वे देवेषु विद्यते। அண்ணன்டா தேவதனை, அண்ணன்டா தலைவன். யாருக்கா தலைவன் கேட்டா, சும்மா நான் தலைவன் தலைவன்னா தொண்டன் இருந்ததை விட நீ தலைவன் சொல்ல முடியும் இல்லையா? தத்வத் तेषु देवतात्वं निरूपयति कः? इदं हविः। भवतु अस्मिन् वाक्ये सर्वं विद्यते। अस्मिन् अर्थे प्रत्ययः विधीयते। कः प्रत्ययः? अण् प्रत्ययः। तर्हि विश्वे देव अण् इति विद्यते। आदिवृद्धिः वैश्वदेव सिद्धानं ङेप् भवति। वैश्वदेवी आमिक्षा। आमिक्षा इति तस्य स्त्रीत्वात् वैश्वदेवी इति स्त्रियां प्रयुज्यते। तप्ते पयसि दधि आनयति सा वैश्वदेवी आमिक्षा। वाजिभ्यो वाजिनम्। पयः तप्तं विद्यते। तप्ते पयसि किञ्चित् दधि निक्षिप्तवान्। किं भवति? आमिक्षा इत्युक्ते तत्र
कठिनतया कश्चन भागः सम्पद्यते अवशिष्टः भागः अतीव द्रवरूपः भवति कठिनरूपस्य भागस्य आमिक्षा इति नाम द्रवरूपस्य भागस्य वाजिनम् इति नाम किं नाम इदानीमपि कुत्रचित् विक्रीयते इति चिन्तये किम् आविन् मध्ये किं वदन्ति तस्य नाम पनीर् इति विद्यते अन्यदपि किञ्चित् वदन्ति योगार्ट् इति विद्यते वा योगर्ट् इति कथं तस्य निष्पत्तिः उत्पत्तिः प्रायः एतत् सदृशमेव इति चिन्तये किञ्चित् शर्करां निक्षिपन्ति तत्र किल एवं स्यात् किञ्चित् पीत्वा तदनन्तरं वद कथमस्ति योगर्ट् इति उच्यते तत्र तप्ते पयसि दधि आनयति सा वैश्वदेवी सा आमिक्षा तत्र या आमिक्षा उच्यते सा वैश्वदेवी इत्युक्ते आमिक्षायाः विश्वे देवाः देवताः वाजिनिमित्त अवशिष्टः भागः केभ्यः इत्युक्ते वाजिभ्यः वाजिनामक देवताभ्यः इति एवम् उच्यते न श्रुतं वा एतत् मीमांसெல்லாம் படிச்சிருக்கீங்க நீங்க மீமாंச பரிபாஷா மீமாंச ஞானப்பிரகாரம்லாம் படிச்சிருக்கீங்களோ நீங்க இருந்திருக்கணுமா அது இவ்வளோ படிச்சிருக்கணும் அதெல்லாம் பார்க்கவே இல்லை அதெல்லாம் படிச்சதோடு இருக்குது அதுக்கப்புறம் இங்கே வந்துருக்கேன் இதுதான் பண்ணுறோம் தவிர சக்தியே வரல பார்க்கணும்னு ஆசை தான் सा वैश्वदेवी आमिक्षा इति उच्यते तत्र पश्य वैश्वदेवी इति उच्यते वैश्वदेवी पदस्य कः अर्थः विश्वे देवाः देवताः अस्याः इति तत्र वस्तुतः देवतापदं न प्रयुक्तम् अस्य इति सूक्तबोधकस्य अथवा हविर्बोधक सूक्तबोधकम् अथवा हविर्बोधकं पदमपि न प्रयुक्तं परन्तु तयोः अर्थयोः वैश्वदेवी इत्यस्य एव स्वतः शक्तिः विद्यते पुरीर्दा அது லட்சணையாக தான் கிடைக்கணும்ன்ற அவசியம் இல்லை किमर्थम् अस्मिन् अर्थे अन् प्रत्ययः विद्यते सा अस्य देवता साன்றதுனால प्रकृति निर्देशः प्रकृत्यर्थः स्वीक्रियते अस्य देवता इति अस्मिन् अर्थे किं विद्यते अन् प्रत्ययः विद्यते तर्हि अन् प्रत्ययस्य स्वतः एव शक्तिः विद्यते इति बोधयति आचार्यः त्वया तावत् किं कथं स्वीकर्तव्यम् इत्युक्ते वैश्वदेवी इत्यत्र लक्षणया एव तयोः पदार्थयोः प्राप्तिः इति वक्तव्यम् पिङ्गाक्षि इत्यत्रापि लक्षणया एव तस्य पदार्थस्य प्राप्तिः इति वक्तव्यम् एवं वैश्वदेवी इत्यादि तद्धितानामपि तदनन्तरम् अनेकमन्यपदार्थे इति किमर्थमुक्तं पिङ्गाक्षि इत्येतदर्थमुक्तं सास्यदेवता इति किमर्थमुक्तं वैश्वदेवी इत्येतदर्थमुक्तम् अनेकमन्यपदार्थे सास्यदेवता इति अनुशासनं विद्यते अतो मम वाक्यं पाणिनिना अनुशिष्टं विद्यते एवं तेन किं ज्ञायते पिङ्गे अक्षिणी यस्याः विश्वे देवाः देवताः अस्याः इति विग्रहदर्शनात् प्रधानषष्ट्यर्थे एव अनुशासनलाभः षष्ट्यर्थे एव इत्युक्ते यः प्रत्ययः विहितः स एव प्रत्ययः तत्र पश्य वैश्वदेवी विद्यते किल विश्वे देव इति पदस्य विश्वे देवाः वाच्याः अण् प्रत्ययस्य एवमपि चिन्त्य अण् प्रत्ययस्य हविः अर्थः अण् प्रत्ययस्य हविः इत्युक्ते तत्र सामान्यं हविः इदाक्तं न तु हविर्विशेषः புரியுதா சாமான்யமா ஏதோ ஒரு ஹவிஸ்னு வாங்கிக்கணுமே தவிர அது இன்ன ஹவிஸ்ன்னு சொல்லக்கூடாது அது அந்த பதத்தை தான் நீ பிரயோகம் பண்ணும் சா வைஸ்வதேவி ஆமிக்ஷான்றதை நீ சொன்னாதான் புரியுதா அவனுக்கு அன் பிரத்யத்துக்கு ஒரு ஹவிஹின்னு அர்த்தம் கிடைக்குமே தவிர சாமான்யமான ஒரு ஹவிஸ் அர்த்தமே கிடையாது ஹவிர் விசேஷம் சொல்றதுன்னா ஆமிக்ஷாவை சொல்லிதான் தீரணும் புரியுதா விஷயம் என்னடா இந்த ஹோமத்துக்கான திரவியம் என்ன அப்படின்னா ஹோமத்துக்கான திரவியம் திரவிய சாமானியத்தை வாங்கிக்கிறான் கொழுக்கட்டடா அப்படின்னும் போது திரவிய விசேஷத்தை வாங்கி तस्य अहिप्रत्ययस्य हविस्सामान्यमर्थः तदनन्तरं तत्र देवतार्थः देवतासामान्यमर्थः परन्तु तदर्थस्य तादृश अर्थस्य प्रत्ययार्थस्य च उभयोः मध्ये सम्बन्धः स्यात् அப்பதான் இல்லட்டா தனித்தனியா ரெண்டு
அரிசியில எள்ள கலக்கிற மாதிரி ஆயிட்டுட்டா, அரிசியில எள்ள கலந்தா கலந்து இருக்கும், ஆனா தனித்தனியா தெரியும். திலதண்டுள்ள நியாயா அப்படின்னு சொல்லலையா உங்களுக்கு? வரலையா உங்களுக்கு? இதுல வருது, வருமா? கைலாலஜியில் வருமா? திலதண்டுள்ள நியாயான்னு வரும் பாரு. அது மாதிரி என்ன ஆயிடும், ஹவிஸ் தேவதா அப்படின்னு வரும் அண்ணு பிரத்தியத்துக்கு. விஸ்வே தேவர்கள் அப்படின்னு அர்த்தம். விஸ்வே தேவர்களை தேவதையாக உடைய ஹவிஸ்னு வரவே வர. அப்ப ஷஷ்டியர்த்தமும் அங்க நீங்க வாங்கிக்கணும். புரியுதா? விவர வாக்கியம் என்ன இருக்கு? விஸ்வே தேவாஹா தேவதாஹா அஸ்யான் போது ரெண்டு அம்சம் இருக்கு. அங்க வந்து இதம் சப்தம் ஒண்ணு இருக்கு, ஷஷ்டி ஒண்ணு இருக்கு. இதம் சப்தத்தினால நீ ஹவிச வாங்கிட்டு, ஷஷ்டினால அதோட சம்பந்தப்பட்டிருக்கக்கூடிய தேவதைகளை வாங்கிக்கணும். இவ்வளவு விஷயம் அங்க இருக்கு. இது உங்களுக்கு தேவதா பிரத்யார்த்த பிரகரணம்னு ஒன்று வரப்போகுது. அதுக்கு சொல்றார். நாம என்ன சொல்றோம், மீமாம்சகால என்ன சொல்றான்ற விஷயம் அங்க வரப்போகுது. அப்ப அந்த அன்புறத்துக்கு அவ்வளவு சக்தி இருக்கு. ஹவிஸ் சாமானியத்தை சொல்றது அது, அதே மாதிரி தேவதையை சொல்றது, அப்புறம் இந்த இவா ரெண்டு பேருக்கும் வந்து பிரகிருத்தி அர்த்தத்தோட இருக்கக்கூடிய சம்பந்தத்தை சொல்றது. இது எல்லாம் இங்க சூத்திரத்தை வச்சு பார்க்கும்போது ஷஷ்டியர்த்தத்தில் தான் கிடைக்கிறது. एवं वैश्वदेवी इत्यादि तद्धितानामपि अनेकमन्यपदार्थे सास्यदेवता इत्यनुशासनेन पिङ्गे अक्षिणी यस्या அதே மாதிரி அங்கே கவனிச்சுக்கோ. பிங்காட்சின்னும் பொழுது என்ன யஸ்யாகான்னு சொல்லிடுற நீ. அப்ப எச்சப்தத்தினால அநேக அந்நிய பதார்த்தம், எச்சப்தத்தினால அந்நிய பதார்த்தத்தை வாங்கிக்கிற. அந்த அந்நிய பதார்த்தத்துக்கும் இந்த வர்த்தி பதார்த்தங்களுக்கு கூடிய சம்பந்தத்தை யார் சொல்றா? ஷஷ்டி சொல்றது. அந்த ஷஷ்டி அர்த்தத்தையும் யார் சொல்றா? இந்த விக்கிரகார்த்தம் சொல்றோம். இந்த சமாசம் சொல்றோம். என்னது என்ன பதம்? அது இல்ல பதம் என்னடா? பிங்காட்சி. பிங்காட்சி பதமானது இங்க பிங்கமான அக்ஷிகளை சொல்லி அந்நிய பதார்த்தத்தை சொல்லி அந்த அந்நிய பதார்த்தத்துக்கும் பிங்கமான அக்ஷிக்கு இருக்கக்கூடிய சம்பந்தத்தையும் சொல்லணும். विश्वे देवाः देवताः अस्याः इति विग्रहदर्शनात् प्रधानषष्ट्यर्थे एव अनुशासन लाभात्। तथा च अरुणया पिंगाक्ष्या एकहायन्या सोमं क्रीणाति इति वाक्ये द्रव्य अनुक्तेः आरुण्यस्य स्ववाक्य उपात्त द्रव्ये एव अन्वय प्रतिपादक अरुणाधिकरण उच्छेदापत्तिः द्रव्यवाचकत्व साधक मूलयुक्तेः सामानाधिकरण्यस्य उत्तरीत्या उपपत्तेः इति प्रपञ्चितम् उत्तरेण बृहद्वैयाकरण भूषणे। विषयम् अनन्तरं पश्यामः। इदानीम् अस्मिन् दिने एव